तस्मै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नव्यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषुः सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रन्नमोभिर्देवमसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व सदा शिवो ऐ वोण् ॐ ऐ क्षय वरटलन्यमगणनं जपै घटतश्चपघटतश् खप झटत झटतौ कपै शशसर् हल ॐ नमः सूर्याय नमः ॐ आदित्यहृदयस्तोत्रम् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैः समागम्यादष्ट्रमभ्यागतोरणम् उपागम्याब्रवीद्रामामगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनम् एव सर्वानरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यावक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजायस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको एषा तेजस्वी रश्मिभावनः एष देवसुरगणान् लोकान् पातिगवस्तविः एष ब्रह्मा च विष्णश्च शिवस्कन्दः प्रजापतिः महेन्द्रोदनदः कालो यमः सोमो यहवाम्पतिः पितरो वसवः साध्यारश्विनो मरुतो मनुः वायुर्वह्निः प्रजा प्राणार्दुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानो हिरण्यरेता दिवाकरः हरितस्व सहस्रार्ची सप्तमरीचिमान् तिम्रोन्मदनः सम्भूतस्टा मार्ताण्ड अंशुमान् हिरण्यगर्भस्थिरा सपनो भास्करो रविः अग्निगर्भोदिते पुत्रा शङ्कस्य शिरनासनः व्योमनादस्तमो भेदीर्युस्सामपारगः घनौष्टिरपां मित्रो विञ्जवीति प्लवङ्गमः अतपि मण्डले मृत्युः पिङ्गलः सर्वतापनः नक्षत्रग्रताराणामधिपो विश्वपावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणनां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्य आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वक्षे नमः तमोग्नाय हिमग्नाय शत्रुघ्नाय अमितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे नासयत्येष वैभूतं तदेव श्रुति प्रभुः पायत्येष तपत्येष वक्षत्येष गभस्तविः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्चक्ररवैश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु पुष्पेषु कान्तारेषु भयेषु च कीर्तियन् पुरुषाः कच्चिन्न अवसीदति राघव पूजयस्मै नमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं यत्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणत्वं वदिष्यसि एवमुक्त्वा तदागस्य जगाम च यदागतम्
एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रेतात्मवान् आदित्यम् प्रेक्ष्य जप्त्वा तु परम् हर्षमवामाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणम् प्रेक्ष्य हुष्ट्यात्मा युद्धाय समुपागमत् सर्वयत्नेन मातावदेतस्य द्रुतोऽभवत् आधारनिरवदन् निरीक्ष रामम् मुदितमानः परमम् प्रहुष्यमानः विशिचरपतिसंक्षियम् विदित्वा सुरगणमज्जगतो वचस्त्वरेति इति श्रीरामायणे युद्धकाण्डे आदित्यहृदयम् नाम सप्तोत्तरशततमः सर्गः। ॐ नमः सूर्याय नमः।